सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीमाधवायै नमः। इति श्रीमद्भागवत महापुराणं नवमस्कन्धः। अथ एकविंशोऽध्यायः। श्रीशुक उवाच विततस्य सुतो मन्युः बृहत्क्षत्रो जयस्ततः महावीर्यो नरो गर्गः संकृतिस्तु नरात्मजः गुरुश्चरन्ति देवश्च संकृतेः पाण्डुनन्दन रन्ति देवस्य हि यशः इहामुत्र च गीयते वियद्वित्तस्य दधतो लब्धं लब्धं बुभुक्षतः निष्किञ्चनस्य धीरस्य सकुटुम्बस्य सीधतः व्यतीयुरष्टचत्वारिंशद् आहान्यापि बत किल घृतपायस संयावं तोयं प्रातरुपस्थितम् कृच्छ्रप्राप्तकुटुम्बस्य क्षुत्रुभ्यां जातवेपतोः अतिथिर्ब्राह्मणः काले भोक्तुकामस्य चागमत् तस्मै संयभजत्सोन्नम् आधृत्य श्रद्धयान्वितः हरिं सर्वत्र सम्पश्यन् स भुक्त्वा प्रययौ द्विजः अतान्यो भोक्ष्यमानस्य विभक्तस्य महीपते विभक्तं व्यभजत्तस्मै वृषलाय हरिं स्मरन् याते शूद्रे तमन्योगाद् अतिथिष्वभिरावृतः राजन्मेधीयतामन्नम् सघनाय बुभुक्षते साधृत्यावशिष्टं यद् बहुमानपुरस्कृतं तच्च दत्त्वा नमश्चक्रे श्वभ्यः श्वपतये विभुः पानीयं मात्रमुच्चेशं तच्चैकपरिदर्पणं पास्यतः पुल्कसोऽभ्याघात् आबोधेयाशुभस्य मे तस्य तां करुणां वाचं निशम्य विपुलश्रमां कृपया भृशसन्तप्त इदमाहामृतं वचः न कामयेऽहं गतिमीश्वरात् पराम् अष्टर्धियुक्ताम् पुनर्भवं वा आर्तिं प्रपद्य किल देहभाजाम् अन्तस्थितो येन भवन्त्यदुःखाः क्षुत्रुश्रमो गात्रपरिश्रमश्च दैन्यं क्लमः शोकविषादमोहाः सर्वे निवृत्ताः कृपणस्य जन्तोः जिजीविषोर्जीवलार्पणान्मे इति प्रभाष्य पानीयं म्रियमाणः पिपासया पुल्कसाया दधाद्धीरो निसर्गकरुणो नृपः तस्य त्रिभुवनाधीशाः फलधाः फलम् इच्छताम् आत्मानं दर्शयाञ्चक्रुः माया विष्णुविनिर्मिताः स वै तेभ्यो नमस्कृत्य निस्सङ्गो विगतस्पृहः वासुदेवे भगवती भक्त्या चक्रे मनः परम् ईश्वरालम्बनं चित्तं कुर्वतो अनन्यराधसः माया गुणमयी राजन् स्वप्नवत् प्रत्यलीयत तत्प्रसङ्गानुभावेन रन्ति देवानुवर्तिनः अभवन् योगिनः सर्वे नारायणपरायणाः गर्गाचिनस्ततो गार्ग्यः क्षत्राद् ब्रह्म ह्यवर्तत दुरितक्षयो महावीर्यात् तस्य त्रय्यारुणिः कविः पुष्करारुणिरित्यत्र ये ब्राह्मणगतिं गताः बृहत्क्षत्रस्य पुत्रो बोध हस्ति यद्हस्तिनापुरम् अजमीडो द्विमीडश्च पुरुमीडश्च हस्तिनः
अजमीडस्य वंश्या स्युः प्रियमेदादयो द्विजाः अजमीडाद् बृहदिषुः तस्य पुत्रो बृहद्धनुः बृहत्कायस्ततस्तस्य पुत्रासीत् जयद्रथः तत्सुतो विशदस्तस्य सेनजित् समजायत रुचिराश्वो दृढहनुः काश्यो वत्सश्च तत्सुताः रुचिराश्वसुतः पारः पृथुसेनस्तधात्मजः पारस्य तनयो नीपः तस्य पुत्रशतं त्वभूते सकृत्व्यां शुककन्यायां ब्रह्मदत्तमजीजनते स योगी घविभार्यायां विश्वक्सेनमधात् सुतं जैगीषव्योपदेशेन योगतन्त्रं चकारः उदक्स्वनस्ततस्तस्माद् बल्लादो बार्हधीशवाः यवीनरो द्विमीढस्य कृतिमान् तत्सुतस्मृतः नाम्ना सत्यधृतिर्यस्य दृढनेमि सुपार्श्वकृते सुपार्श्वात् सुमतिस्तस्य पुत्रः सन्नतिमांस्ततः कृतिर्हिरण्यनाभाधियो योगं प्राप्य जगौ स्मशटे संहिताः प्राच्य साम्नां वै निपो युग्रायुधस्ततः तस्य क्षेम्यः सुवीरोत सुवीरस्य रिपुञ्जयः ततो बहुरतो नाम पुरुमीडो प्रजोऽभवत् नलिन्यामजमीडस्य नीलशान्तिसुतस्ततः शान्ते सुशान्तिस्तत्पुत्रः पुरुजोर्कस्ततोऽभवत् बर्याश्वस्तनयस्तस्य पञ्चासन्मुद्गलादयः यवीनरो बृहदिषुः काम्पिल्यः सञ्जयः सुताः बर्म्याश्वः प्राहपुत्रामि पञ्चानां रक्षणाय हि विषयाणामलमिमे इति पञ्चालसंहिताः मुद्गलाद् ब्रह्मनिर्वृत्तं गोत्रं मौद्गल्यसंहितं मिथुनं मुद्गलाद् भार्याद् दिवो दासः पुमानभूत् अहल्या कन्यका यस्यां शतानन्दस्तु गौतमात् तस्य सत्यधृतिः पुत्रो धनुर्वेदविशारदः शरद्वांस्तत्सुतो यस्माद् उर्वशी दर्शनात् किल शरस्तम्भे पतद्रेतो मिथुनं तदपूचुभं तद्दृष्ट्वा कृपया गृह्णात् चन्तनुर्मृगयां चरन् कृपः कुमारः कन्या च द्रोणपत्न्या भवत्कृपी। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे एकविंशोऽध्यायः। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीमाधवायै नमः। इति श्रीमद्भागवत महापुराणं नवमस्कन्धः अथ द्वाविंशोऽध्यायः। श्रीशुक उवाच मित्रेयुश्च दिवो दासाद् च्यवनस्तत्सुतो नृप सुदासः सह देवोत सोमको जन्तु जन्मकृत् तस्य पुत्रशतं तेषां यवीयान् पृषत सुतः द्रुपदो द्रौपदी तस्य दृष्टद्युम्नाधयः सुताः दृष्टद्युम्नाद् दृष्टकेतुः भार्याः पञ्चालका इमे यो अजमीडसुतो ह्यन्यः ऋक्षः संवरणस्ततः तपत्यां सूर्यकन्यायां कुरुक्षेत्रपतिः कुरुः परीक्षित्सुधनुर्जह्नुः निषधाश्वः कुरोः सुताः सुहोत्रो बुत्सुधनुषः च्यवनोत ततः कृति वसुस्तस्योपरि चरो
बृहद्रथमुखास्ततः कुशाम्भमत्स्य प्रत्यग्र चेदिपाद्याश्च चेदिपाः बृहद्रथात् कुशाग्रोऽभूत् ऋषभस्तस्य तत्सुतः जज्ञे सत्यहितोपत्यम् पुष्पवांस्तत्सुतो जहुः अन्यस्यां चापि भार्यायां शकले द्वे बृहद्रथात् ते मात्रा बहिरुत्सृष्टे जरया चाभिसन्दिते जीवजीवेति क्रीडन्त्या जरासन्दो अभवत्सुतः ततश्च सह देवोऽभूत् सोमापिर्यच्छ्रुतश्रवाः परीक्षितानपत्योऽभूत् सुरतो नाम जाह्नवः ततो विदुरतस्तस्मात् सार्वभौमस्ततो अभवत् जयसेनस्तत्तनयो राधिको अतो युतो ह्यभूत् ततश्च क्रोधनस्तस्माद् देवातिथिरमुष्य च ऋषयस्तस्य दिलीपोऽभूत् प्रतीपस्तस्य चात्मजः देवाभिषन्तनुस्तस्य बाह्लीक इति चात्मजाः पितृराज्यं परित्यज्य देवापि स्तुवनं गतः अभवच्चन्दनो राजा प्राङ्महाभिषसंहितः यं यं कराभ्यां स्पृशति जीर्णं यौवनमेति सः शान्तिमाप्नोति चैवाग्र्यां कर्मणा तेन शन्तनुः समाध्वाद्दश तद्राज्ये नववर्ष यदा विभुः शन्तनुर्ब्राह्मणैरुक्तः परिवेतायमग्रभुक् राज्यं देहि अग्रजायाशु पुरराष्ट्रविवृद्धये एवमुक्तो द्विजैर्ज्येष्ठं चन्तयामास सोऽब्रवीत् तन्मन्त्रिप्रहितैर्विप्रैर्वेदाद् गिरा वेदवादातिवादान्वै तदा देवो ववर्षः देवाभिर्योगमास्ताय कलापग्राममाश्रितः सोमवंशे कलौ नष्टे कृताद्धौ स्थापयिष्यति बाह्लीकात् सोमदत्तो भूद् भूरिर्भूरिश्रवास्ततः शलश्च सन्तनोरासीद् गङ्गायां भीष्मात्मवान् सर्वधर्मविदां श्रेष्ठो महाभागवतः कविः वीरयूताग्रनीर्येण रामोऽपि युदितोषितः शन्तनोर्दाशकन्यायां जज्ञे चित्राङ्गदसुतः विचित्रवीर्यश्चावरजो नाम्ना चित्राङ्गदो हतः यस्यां पराशरात् साक्षात् अवतीर्णो हरेः कला वेदगुप्तो मुनिकृष्णो यतोऽहमिदमद्य गां हित्वा स्वशिष्यान् पैलादीन् भगवान् बादरायणः मह्यं पुत्राय शान्ताय परं गुह्यम् इदं जगौ विचित्रवीर्योतो वाह काशीराजसुते बलात् स्वयंवरादुपानीते अम्बिकाम्बालिके उभे तयोरासक्तहृदयो गृहीतो यक्ष्मणामृतः क्षेत्रे प्रजस्य वै भ्रातुः मात्रोक्तो बादरायणः धृतराष्ट्रं च पाण्डुं च विदुरं चाप्यजीजनत् गान्धार्यां धृतराष्ट्रस्य जज्ञे पुत्रशतं नृप तत्र दुर्योधनो ज्येष्ठो दुःशला चापि कन्यका शापान्मैथुनरुद्धस्य पाण्डोः कुन्त्यां महारथाः जाता धर्मानिलेन्द्रेभ्यो युधिष्ठिरमुखास्त्रयः नकुलः सहदेवश्च माध्यां नासत्यधस्रयोः
द्रौपद्यां पञ्चभ्यः पुत्रास्ते पितरो अभवत् युधिष्ठिरात् प्रतिविन्ध्यः श्रुतसेनो वृकोदरात् अर्जुनात् श्रुतकीर्तिस्तु शतानीकस्तु नाकुलिः सह देवसुतो राजन् श्रुतकर्मा तथा परे युधिष्ठिरात् तु पौरव्यां देवकोत्तघटोत्कचः भीमसेनाधिडिम्बायां काल्यां सर्वगतस्ततः सह देवात् सहोत्रं तु विजयासूतपार्वती करेणुमथ्यां नकुलो निरमित्रं तथार्जुनः इरावन्तम् उलूप्यां वै सुतायां बभ्रुवाहनं मणिपूरपते सोऽपि तत्पुत्रः पुत्रिकासुतः तव तात सुभद्रायाम् अभिमन्युरजायत सर्वातिरथजिद्वीरः उत्तरायां ततो भवान् परिक्षीणेषु कुरुषु द्रौणीर्ब्रह्मास्त्रतेजसा त्वं च कृष्णानुभावेन सजीवो मोचितोऽन्तकात् त्वमेव तनयास्तात जनमे जयपूर्वकाः श्रुतसेनो भीमसेनः उग्रसेनश्च वीर्यवान् जनमे जयस्त्वां विदित्वा तक्षकान्निधनं गतं सर्पान् वै सर्पयागाग्नौ सहोष्यति रुषान्वितः कावशेयं पुरोधाय तुरं दुरकमेधयाट् समन्तात् पृथिवीं सर्वां जित्वा यक्ष्यति चाध्वरैः तस्य पुत्रशतानीको याज्ञवल्क्यात् त्रयीं पठन् अस्त्रज्ञानं क्रियाज्ञानं शौनकात् परमेष्यति सहस्रानीकस्तत्पुत्रः ततश्चैवाश्वमेधजः असीमकृष्णस्तस्यापि नेमिचक्रस्तु तत्सुतः गजाह्वये हृते नद्याः कौशाम्भ्यां साधुवत्स्यति उक्तस्ततश्चित्ररथः तस्मात् कविरथः सुतः तस्माच्च वृष्टिमांस्तस्य सुषेणोत्तमहीपतिः सुनीतस्तस्य भविता नृचक्षुर्यत् सुखी नलः परिप्लवः सुतस्तस्मात् मेधावी सुनयात्मज नृपञ्च यस्ततो धूर्वः तिमेस्तस्मात् जनिष्यति तिमेर्बृहत् रथस्तस्मात् शतानीकः सुदासजः शतानीकाद् दुर्धमनः तस्यापत्यं बहिनरः दण्डपाणिर्निमिस्तस्य क्षेमको भविता नृपः ब्रह्मक्षत्रस्य वै प्रोक्तो वंशो देवर्षि सत्कृतः क्षेमकं प्राप्य राजानं संस्थां प्राप्स्यति वै कलो अतमागधराजानो भवितारो वदामि ते भविता सह देवस्य मार्जारीर्यच्छ्रुतश्रवाः ततो अयुतायुस्तस्यापि निरमित्रोत तत्सुतः सुनक्षत्रः सुनक्षत्राद् बृहत्सेनोत कर्मजित् ततः श्रुतञ्जयाद् विप्रः शुचिस्तस्य भविष्यति क्षेमोत सुवृतस्तस्माद् धर्मसूत्रशमस्ततः द्युमत्सेनोत सुमतिः सुभलो जनिता ततः सुनीतः सत्यजिदत विश्वजित् यद्रिपुञ्जयः बार्हद्रताश्च भूपालाः भाव्याः साहस्रवत्सरम्। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे 22 सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द।